ओम सहस्रशीरेखा पुरुषः सहस्राक्षः सहस्रपाद सभूमिगुं सर्वतस्पृतवाक्त्यतिष्ठत् दशांगुलं मां पुरुष एवेदगुं सर्वं यद्भूतं यच्च भाव्यं मां हुतामृतत्वस्य शानो यदन्नेन तिरोहति एतावानस्य महिमा तु ज्यायांश्च पुरुषः पादोस्य विश्वा भूतानि त्रिपादस्यामृतं दिवि त्रिपादुर्ध्व उदयत्पुरुषः पादोस्येह भवत्पुनः ततो विक्वं व्यक्रामत्साशनानशने अभि ततो विराड जायत विराजो अधिपुरुषः सजातो अत्यरिच्यत पश्चात् भूमिमथो पुरः तस्माद्यज्ञात् सर्वभूतः संभृतं प्रेखराज्यं मा पशुस्तांश्चक्रे वायव्या धारण्या ग्राम्याश्च जे तस्माद्यज्ञात् सर्वभूतरेचाः सामानि जगिरे छन्दागुंसि जगिरे तस्माद्यजुस्तस्मादजायत तस्मादश्वा अजायन्त जेकेचो भयादतः घावो हजगिरे तस्माद्तस्माज्जात अजावयः तं यज्ञं बर्हिखि प्रोक्षन् पुरुखं जातमग्रतः तेन देवा अयजन्त साध्य रेखयश्च जे यत्पुरुखं यददुः प्रतिधाव्य कल्पयन्ना मुखं किमस्यासित् किं बाहु किमुरुपादा उच्येते ब्रह्मणस्य मुखमासित् बाहुराजन्यः कृतः पुरु तदस्य यद्वैश्यः पद्भ्याघुसूत्रो अजायत चंद्रमा मनसो जातश्चक्षोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत नाभ्या आसीदन्तरिक्षगो शीर्ष्णोद्योः समवर्तत पद्भ्यां भूमिर्दिशः श्रोत्रात् तथा लोकां अकल्पयन् यत्पुरुखेण हविखादेव यज्ञमतन्वत वसन्तोऽस्यासीदज्यं ग्रीक्म इद्वाह शरद्धविः सप्तस्यासन् परिधयस्त्रिः सप्तसंविदः कृताः देवा यद्यज्ञं तन्वान अवदनं पुरुखं पशुम् यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्न तेहनाकं महिमानः सचन्त यत्र पूर्वे सन्ध्याः सन्ति देवा।